उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोऽपि यजापपरमं जाप्यं प्राग्जन्मन्यशिक्षताम्। गजेन्द्रोवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषाय विधीयाय परेशाय धीमहि यस्मिन्निदं यतश्चेदं येनेदं याइदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्येषेण रहस्यात्मनेदं निजमायया कृतं क्वचिद्विभातुं क्वचित् तत्तरोहितम् अविद्यते साक्षिभयं तदिच्छिते स आत्ममूलोऽवतु महापरात्परा कालेन पञ्चत्वमुतेषु कृतनषु लोकेषु कालेषु च सर्वेषु तमस्य दाशीतगहरं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवादिशया पदं विदो जन्तुर्पुनः कोऽधिगन्तुमेरितं यथा न तस्याकृतिविचेष्टितो दुरक्षनुक्रमणः सामावतु दुर्दिच्छवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः साधवः चरन्तलोकप्रतं वनं वने भूतात्मभूतासु दर्शने गतिः न यस्य न विद्यते यस्य न जन्म कर्म वा नापरूपे गुणदोष एव वा तथापि लोकप्रेषं भवाप्येष मायये कालमुच्यते तस्मै नमः परेशाय ब्राह्मणे अनन्तसत्तये अरूपारूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरं मनश्चेदशामपि शब्देन प्रतिलभ्यास नैष्कर्मेण विपश्चिता नमः केवल्यनाथाय निर्विनाशिकशम्भुदे नमः शान्ताय घोराय मूलाय कुलधर्मिणे निविष्याय शम्याय नमो ज्ञानगणाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणाधिष्ठि सर्वप्रत्ययहेतवे अतच्छात्सो युक्ताय सदाभ्यासाय ते नमः नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाङ्गमानाय महर्णवाय नमो पवर्गाय परायणाय पुरारणीचन्नदुष्णपाय दक्षो भवेत्स्फुरितमानसाय नैष्कर्मभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मार्गे प्रपन्नपशुपाशविमोक्षणाय मुक्त्याय भूरिकरुणाय नमो लयाय स्वांसेन सर्वतनुभिन्नसि प्रतीत प्रत्यादिगो भगवते प्रीते नमस्ते आत्मात्मजाग्य वित्तजनेषु शक्तये निष्प्रापणाय गुणसङ्गविवर्जिताय मुक्त्यात्मविशुद्धये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मभारतविमुक्तकामा भजन्त इष्टां गतिमानवर्ति किं त्वाशिशोरधिपदेयमव्ययं करोतु मेद्यावधियो विमोक्षदा एकान्तनो यस्य न कञ्चनार्थो वाचिन्त्यये वै भगवत्प्रपन्ना अत्यद्भुतं त्वच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमङ्गना तमक्षरं ब्रह्म परं परेश प्रत्यात्मध्यात्मिकयोगियोग्यम् अतेन्द्रियं सूचमिवातिदूरं मडन्तमत्यं परिपूर्णमेधि यस्य ब्रह्मदेवो देवा वेदालोकाचराचरा नामरूपविभेदेन वलभ्या च कलयकृता यथा चिदोग्ने सवितुर्गवस्तयो हृणयातिशय्याति सरोचस्य तथा यतोऽहं गुणसम्प्रवाहो बुद्धिमनाघानि शरीरसङ्गा शवैन देवासुरमर्त्याङ्ग न स्त्री न षडो न पुमान् न जन्तुः नायं गुणो कर्म न शल्यचाश निषेधिशेषु जयतादिशेषः जिजीविषेन्नामुवाकि महन्तवाहिश्च प्रतये भवायना
जिजीविषेणाहमिहामुया किमन्तर्बहिश्चाभितयोः इच्छामि कालेन न यस्य इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसिदं विश्वं वेदसं विश्वात्माजं परं ब्रह्म रतोऽस्मि पदं पदं योगनिधि कर्माणो हृदयो मग्नाविते योगिनायं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तोभ्यं सर्वेग शक्तित्रयाखिलत्रिगुणाय प्रपन्नपालाय दुरन्तिशक्तये गदेन्द्रियाणामनवाप्यवर्तमने नायं वेदशमात्मानं यक्षत्यान्तयाह्यं हृतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुकुवाच एवं गजेन्द्रमुपवर्गत निर्विशेषं ब्रह्मादयो विदतलिङ्गविदाभिमानाः नयते यतोपास्यशुपन्न खिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दीपिते यशस्तत्वन्त्यभिः सहसंस्तुवद्भिः छन्नो मयेन गरुणेन शमूह्यमानश्चक्रायुधो भयगं दाशुतो गजेन्द्र शोता शरशुरबलेन गृह्यते आतोत् तवा गरुत्मतिहरिं ख उपातचक्रम् उच्छिप्रसाम्बुजकरं गिरिमाकृच्छान्नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजा सहसावतीर्य सङ्ग्राह्यमाशु सरसा कृपयोज्जुहार ग्राहातविपाटिमुखादग्निदगिरीडगजेन्द्रं सम्पश्यतां हरिरमुमुचुस्त्रियाणाम्